कलशहस्ताय सर्वामर विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरी वन्दना विशिष्ट रोगौषध बोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोह धन्वन्तरीं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरीं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरीं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरीं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरीं वैद्यवरं नमामि। पुंसां गदानां विदिते निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वन्तरीं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरीं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावै शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरीं वैद्यवरं नमामि। आसाध्यवर्जं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरीं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरी वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरी वन्दना विशिष्ट रोगौषध बोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोह धन्वन्तरीं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरीं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरीं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरीं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरीं वैद्यवरं नमामि। पुंसां गदानां विदिते निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वन्तरीं वैद्यवरं नमामि।
देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावै शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्चं पर्याप्यासाध्यवया सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्यविरचिता धन्वन्तरिवन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्रीमहाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्रीमहाविष्णवे नमः। श्री धन्वन्तरी वंदना। विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसाङ्गदानां विविधे निदाने लिङ्गे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावै शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्चं पर्याप्यासाध्यवया सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्यविरचिता धन्वन्तरिवन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्रीमहाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्रीमहाविष्णवे नमः। श्री धन्वन्तरी वन्दना। विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं
प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विदिते निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुम् प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विदिते निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि।
विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसाङ्गदानां विदिते निदाने लिङ्गे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावै शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। आसाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म
निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। आसाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना। विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुम् प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भव प्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावैः शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। आसाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना।
सर्वौषधबोधभावात् रोगव्रजाभावविधानवीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुम् प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसाङ्गदानां विदिते निदाने लिङ्गे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यै बहुभिस्तु भावै शरीरजातैर्गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना विशिष्ट रोगौषधबोधभावात् रोगव्रजाभावविधानवीरम् न तद्वयान्तश्च कदापि मोहो धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुम् प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमप्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसाङ्गदानां विदिते निदाने लिङ्गे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्य
बहुभिस्तु भावै शरीर जाते गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः। श्री धन्वन्तरि वन्दना विशिष्ट रोगौषधबोध भावात् रोगव्रजाभाव विधान वीरम् न तद्वयान्तश्च कदापि मोह धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुम् प्रबुद्ध सांगागद वेद विद्युं धन्वन्तरिं वैद्यवरं नमामि स्वस्थेषु मैत्रीं करुणां रुजाते प्रीति सुसाते विधानमेव उपेक्षणं सासु मुमुक्षुमध्ये धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणाम् निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चित्य पथ्येन ददघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसाङ्गदानां विविधे निदाने लिङ्गे सुशान्तौ च भव प्रवृत्तौ चतुर्विध ज्ञान विशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्यै बहुभिस्तु भावै शरीर जाते गतपीडितानाम् आयुप्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्चं पर्याप्यासाध्यवयात् सिद्धसुयोगसन्धै निघ्नन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि इति हरिनारायण शर्मा वैद्य विरचिता धन्वन्तरि वन्दना समाप्ता। नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रिलोक्यनाथाय श्री महाविष्णवे नमः।